జై శ్రీకృష్ణ. కృష్ణ కర్ణామృతం రాసక్రీడ. అంగనామంగనామంతరే మాధవో మాధవం మాధవం చాంతరేణాంగనా ఈత్తమా కల్పితే మండలే మధ్యగః సంజగౌ వేణునా దేవకీ నందనః केकिकेकादृतानेकपङ्केरुहा लीनहंसावली हृद्यता कंसवंसाटवीदाहदावानलः संजगौ वेणुना देवकी नन्दनः क्वापि वीणाभिराराविना कंपितः क्वापि वीणाभिरा किङ्किणी नर्तितः क्वापि वीणाभिरामन्तरं गापितः संजगौ वेणुना देवकी नन्दनः चारुचन्द्रावलीलोचनै चुम्बितो गोपगोवृन्दगोपालिकावल्लभः पल्लवीवृन्दवृन्दारकः कामुकः संजगौ वेणुना देवकी नन्दनः मौलिमालामिलन्मत्तभृङ्गीलता भीतप्रिया विभ्रमालिङ्गितः सहस्रगोपीकुचाभोगसम्मेलितः संजगौ वेणुना देवकी नन्दनः चारुचामीकराभासभामा विभुः वैजयन्ती लतावासितो रहस्थलः नन्दवृन्दावने वासिता मध्यगः संजगौ वेणुना देवकी नन्दनः बालिका तालिका ताललीलालया सङ्गसन्दर्शिता भ्रूलता विभ्रमः गोपिका गीतदत्तावदानस्वयं संजगौ वेणुना देवकी नन्दनः पारिजातं समधृत्य राधावरो रोपयामासा भामा गृहस्याङ्कणे सीते वटे यामुनीये तटे संजगौ वेणुना देवकी नन्दनः. जय श्रीकृष्ण.